प्रिय भक्तों, अकेले में और अपने मन में की हुई प्रार्थना इतनी जल्दी व्यर्थ नहीं जाती है। अगर आप अकेले ही सच्चे मन से भगवान शिव को ध्यान करके उनके इस चमत्कारी मंत्र को 21 बार भी सुन लेंगे तो शास्त्रों में ऐसा माना गया है कि भगवान शिव आपकी मनोकामना अवश्य पूरी करेंगे। वह बहुत प्रसन्न हो जाएंगे आपसे। अधिकतर लोग भगवान शिव से खूब ढेर सारा लाखों करोड़ों का खजाना मांगते हैं। तो अगर आपकी भी इच्छा लाखों करोड़ों पैसों को पाने की है, चिंता ना करो, सिर्फ 21 बार मंत्र सुनकर छोड़ दो, आपको पूरा पैसा एक साथ प्राप्त हो जाएगा। या हो सकता है आपके घर में ही कहीं गुप्त पैसा प्रकट हो जाए और आप देखते ही देखते महाधनी व्यक्ति बन जाएं। तो चलिए शुरू करते हैं। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्री महेश्वराय नीलकंठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं त्रिनेत्रहराय भगवते शिपिवष्टाय श्रीमहेश्वराय नीलकण्ठाय च नमो नमः। ॐ कपालं त्रिशूलं सदैव सुमुखीं।